मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। परम सम्माननीयः व्यासश्री परिवारस्य सारस्वत साधकाः महामान्याः विद्वत्पुङ्गवाः सदस्याः अद्य व्यासश्री ज्ञानदीप व्याख्यानमालायाः 97तमं व्याख्यानं तत्र सौभाग्यात् समागतायां तिथौ गुरुपूर्णिमायाम् एव गुरुवैशिष्ट्यमुदरीकृत्य अस्माकं व्याख्यानं भविष्यति। तदर्थं गुरुपरम्पराया सिद्धहस्ता गुरुमूर्ति स्वरूपिणी पंडितकुले लब्धजन्मना योगिनी व्यास महोदया अस्माभिः सह अद्य मिलिताः सन्ति। भवन्तः इतः पूर्वम् आचार्याणां व्याख्यानं श्रुतवन्तः, अद्यापि श्रुष्यन्ति। अद्य तु विषयः अस्माभिः प्रदत्तः अस्ति यत् गुरु वैशिष्ट्य प्रतिपादित अष्टकादि काव्येषु गवेषणाधारा। अष्टकं भवति 27 नक्षत्रमाला भवति, 50 अर्धशतकं भवति, शतकं भवति। कदाचित् गद्यकाव्येषु अपि गुरोः वैशिष्ट्यं प्रतिपादितमस्ति। तत्सर्वम् आहत्य केवलमेव गुरुवैशिष्ट्यं, संस्कृतसाहित्ये गुरुवैशिष्ट्यं, भारतीय संस्कृतो गुरुवैशिष्ट्यं, भारतीय प्राचीन वैदिक युगे गुरुवैशिष्ट्यम् इत्यादि विषयान् उदरीकृत्य यथा व्याख्यानं भविष्यति, तथा गवेषणं कर्तुम् अस्माकं शोध छात्राः सक्षमाः भविष्यन्ति। तदर्थं मनसि निधाय नवीनविषयस्य परिकल्पनं कृतम्। अत्र अर्वाचीनधारा प्राचीनधारा च आगमिष्यति। अद्य तु फेसबुक पटले भवद्भिः एव अवश्यमेव दृष्टमेव बहुनां कवीनां बहवः गुरुवन्दनात्मकश्लोकाः अस्माभिः दृष्टाः। अतएव गुरुवैशिष्ट्यम् उदरीकृत्य प्राचीनकाले यथा रचना आसीत् इदानीमपि तथैव रचना प्रचलति। तर्हि अद्य अस्माकं कार्यक्रमे एतावत् प्रमुखाः भवन्ति ते योगिनी व्यास महोदयाः अस्माकं कृते स्वागतवाक्यं व्याहर्तुं समागताः सन्ति। प्रोफेसर प्रमोद चंद्र मिश्रवर्याः अस्माकं सर्वेषां गुरवः। गुरुपूर्णिमावसरे तेषां चरणकमले अस्माकं भक्तिपुष्पाञ्जलिः। अपि च अस्माभिः सह संयुक्ताः सन्ति दुर्गाशरण रथ महोदयाः। वैदिकं मङ्गलवाक्येन अस्माकं विघ्नं विनाशयिष्यन्ति। अपि च पूर्णचन्द्र उपाध्याय महोदयाः, वरिष्ठाः विद्वांसः प्रोफेसर महोदय आचार्याः, नारायण नमोदरी महोदयाः, श्री ललिता राणी महोदयाः, प्रकाश महोदयाः अस्माभिः सह संयुक्ताः सन्ति। सर्वेभ्यः एकवाक्येन अहं स्वागतं व्याहरामि। इदानीं समयः समागतः। अहम् अनुरुन्धे दुर्गाशरण रथ महोदयाः एव मंगलवाक्येन कार्यक्रमं प्रारम्भयन्तु। प्रशान्तमोहला महोदयाः अपि आगमिष्यन्ति। आगमनं यावत् वयं तावत् कार्यम् अग्रे सारयामः। दुर्गाशरण रथ महोदय कृपया मंगलवाक्यम् उपस्थापयन्तु। श्री गुरुभ्यो नमः। हरिः ओम्। बृहस्पते अधियदर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्दीदयच्छवो सरुतः प्रजात्स्मासु द्रवीणन्धेहि चित्रम् चक्षुषः पिता मनसा हि धीरो घृतमेने अजनन्नं नामाने यदेदन्ता अददृहन्त पूर्व आदिद्या वा पृथिवी अप्रथेताम्
यो नः पिता जनिता यो विधाता धामः निवेद भुवनानि विश्वा यो देवानान्नामधा एक एव तज्ञो सम्प्रश्नं भुवनायन्त्यन्या परो दिवा पर एना पृथिव्या परो देवेभिरसूरैर्यदस्ति कग्स्वद्गर्भं प्रथमं दध्रापो यत्र देवाः समपश्यन्त पूर्वे। हरिः ओम्। धन्यवादः दुर्गासनरथ महोदयः। भवन्तः जानन्ति अस्माकं मध्ये सर्वेषां गुरुकल्पाः सन्ति प्रमोदचन्द्रमिश्रवर्याः। अहम् इदानीं मनोज्ञे ते स्वागतवाक्यं स्वागतश्लोकपुष्पम् अस्माकं पुरस्तात् उपस्थापयिष्ये। आचार्यः प्रमोदचन्द्रमिश्रवर्यः। व्यासत्रयं नमस्कृत्य व्यासश्री सदसि स्वयं प्रमोदमिश्रः कुरुते विदुषान् स्वागतं मुदा। जानन्ति भवन्तः प्रसिद्धं पद्यं वर्तते मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धान्त कौमुदीयं विरच्यते तथा तदनुसारेण अद्य उच्यते व्यासत्रयं नमस्कृत्य व्यासश्री सदसि स्वयं प्रमोदमिश्रः कुरुते विदुषान् स्वागतं मुदा। त्रयः व्यासाः के एतद् विवरणं पश्चात् सम्प्रति न उन्मोचयिष्यामि, यथावसरं वदिष्यामि। अस्मिन् अवसरे अस्माकं अध्यक्षपादाः विदुषां वरेण्याः आचार्याः हरे कृष्ण सत्पथि महोदयाः विराजन्ते। वयं तेषां कृते आदौ कार्यक्रमस्य प्रारम्भे स्वागतं सुस्वागतं व्याहरामः। एवं भूताः वाग्मिप्रवराः कुलपतिप्रवराः अस्माकं सर्वेषां परमवन्दनीयाः गुरवः आचार्याः हरे कृष्ण सत्पथि महोदयाः येषां वचनामृतम् इतः पूर्वं सर्वैः जनैः श्रुतं। समग्र भारतवर्षस्य यदा यदा यत्र कुत्रापि सभा भवति, यदि आचार्याः सतपथि महोदयाः सन्ति तदा वरिष्ठाः अपि विद्वांसः कामयन्ते कदा आचार्याणां हरे कृष्ण सतपथिपादानां वचनामृतं अस्माकं कर्णकुहरं प्रवेक्ष्यति इति। एवं भूताः विद्वत्प्रवराः अस्माकं अध्यक्षपादाः केवलं मानवाः अपि तु देवाः अपि येषां वचनामृतेन परितुष्टाः भवन्ति। इतः पूर्वं भगवतः श्रीजगन्नाथस्य घोषयात्रावसरे धाराविवरणं सर्वैः श्रुतं। देवाः अपि परितुष्टाः, देवाः सन्तुष्टाः, परितृप्ताः, परितुष्टाश्च। अस्माकं सम्प्रति समयः समागतः। वयमपि श्रोष्यामः तेषां वचनामृतं। तेषां आदौ वयं स्वागतं कुर्मः। येषां बुधानां वचनामृतानां पिपासवः सन्ति बुधे सधन्याः सुस्वागतं स्वागतमत्र तेषां सतां हरे कृष्ण महोदयानां। येषां बुधानां वचनामृतानां पिपासवः सन्ति के बुधेषु जे धन्याः वरिष्ठाः महान्तः विद्वांसः जेता येषां वचनामृत पिपासवः सन्ति तेषां वयं अत्र स्वागतं सुस्वागतं व्याहरामः। कार्यक्रमस्य प्रारम्भे येषां बुधानां वचनामृतानां पिपासवः सन्ति बुधे सधन्याः सुस्वागतं स्वागतमत्र तेषां सतां हरे कृष्ण महोदयानाम्। अत्र अस्मिन् महनीये कार्यक्रमे आलोचिका महोदयाः सन्ति। योगिनी हिमांशु व्यास महाभागा तासां वयं स्वागतं कुर्मः अस्मिन् व्यासश्री ज्ञान मंडपे। एवं भूतः मंडपः विरलः
समग्रे धरणी तले इति वयं वदामः। किमर्थं यस्य कार्यक्रमः यथा कालं प्रारभते, यथा कालं नाम साक्षात् चतुर्थे वादने नाम चतुर्थे वादने, किंतु परिसमाप्तिः कदा भविष्यति तत्र यद्यपि समयसीमा निर्दिष्टा अस्ति तथापि कदाचित् कदाचित् व्यतिक्रमः संजायते कारणद्वयम्। प्रथमं कारणं भवति विषयगौरवम्, द्वितीयं कारणं भवति रसधारा। कदाचित् एवं विषयः आयाति, कदाचित् एवं विवेचकाः समायान्ति येषां कण्ठतः पुनः पुनः श्रोतुम् अस्माकं श्रोतॄणां मनसि काचित् अपूर्वा समीहा संजायते। न केवलं एतत् अपितु कदाचित् अपूर्वा रसधारा स्फुरति, यस्याः रसधारायाः मध्ये व्याघातं उत्पादयितुं केऽपि न कामयन्ते, तदर्थं व्याख्यानं दीर्घतरं भवति। सर्वे च शुश्रूषवः एकान्तधिया स्वच्छाहं सानन्दं सश्रद्धं शृण्वन्ति आदितः अन्तं यावत् एवं भूता स्थितिः जायते। धन्याः ते अस्य कार्यक्रमस्य जे भवन्ति बुद्धेश्वर षडङ्गिनः, यस्य येषां महोदयानां प्रचेष्टया प्रतिरविवासरं अभिनवः कार्यक्रमः विधीयते। वयं पश्यामः, अरे गतरविवासरे तु एवं आसीत्, अद्य किं भवति इति सर्वेषां मनसि उत्कण्ठा। पुनः ते एवं संयोजयन्ति, कदाचित् समयानुसारं, समय अस्ति घोषयात्रा, तदर्थं रथयात्रा विषयकं विषयं चिन्वन्ति आचार्याः व्याख्याकाराः आलोचयन्ति च। तथा अद्य गुरुपूर्णिमा, तदर्थं विषयः गुरुवैशिष्ट्य प्रतिपादित अष्टकेषु गवेषणाधारा, अष्टकादिकाव्येषु गवेषणाधारा। अत्र महोदयाः सन्ति आलोचिकाः आचार्य हिमांशु व्यासमहाभागाः। तासां वयम् आदौ कार्यक्रमस्य प्रारम्भे स्वागतं कुर्मः। अस्मिन् अवसरे अहं मम व्यासत्रयं नमस्कृत्य व्यासश्री सदसि स्वयं प्रमोदमिश्रः कुरुते विदुषान् स्वागतं मुदा इति यदुक्तं तत्र व्यासत्रयं इति किं परिष्करोमि। प्रथमः व्यासः व्यासश्री कार्यक्रमः, द्वितीयः व्यासः व्यासपूर्णिमाख्यः अवसरः, तृतीयः व्यासः अस्माकं आलोचिका स्वयं हिमांशु व्यासः। एवं व्यासत्रयं नमस्कृत्य वयं कार्यक्रमस्य प्रारम्भं कुर्मः। आचार्याणां योगिनी महोदयानां हिमांशु व्यास महाभागानां स्वागतं कुर्मः अस्मिन् ज्ञानमण्डपे। आचार्या योगिनी वन्द्या हिमांशु व्यासनामिका तस्याः सुस्वागतं कुर्वे व्यासश्री ज्ञानमण्डपे। ततः वयं पश्यामः बुद्धेश्वर षडङ्गिनः समन्वयक महोदयाः जे समयानुसारं विषय संयोजनं कुर्वन्ति। सर्वत्र परमा शोभा आगच्छतु, सुषमा वृद्धि भवतु व्यासश्री कार्यक्रमस्य। तदर्थम् अनेके जनाः आकृष्टाः सन्तः अत्र श्रवणं कुर्वन्तु। देवभाषा विरचित काव्यानां गौरवस्य श्रवणं कुर्वन्तु। तदर्थं ते बुद्धेश्वर षडङ्गिनः धन्याः मान्याः, तेषां वयं स्वागतं कुर्मः। व्यासश्री परमा शोभा वृद्ध्यर्थं ये धृतव्रताः सादरं स्वागतं तेषां बुद्धेश्वर षडङ्गिनां। व्यासश्री परमा शोभा वृद्ध्यर्थं ये धृतव्रताः, येषाम् एवं कठोर व्रतमस्ति, यत् एवं भूतं कार्यक्रमं वयं समग्र देशस्य विद्वत्तल्लजान् एकत्रीकृत्य संयोजयिष्यामः। सा
प्रचेष्टा सफला भवति। प्रति रविवासरम् अस्माभिः अखिलखि क्रियते। अस्तु नाम तेषाम् अस्माभिः स्वागतं सुस्वागतं विधीयते। व्यासश्री परमाशोभा वृद्ध्यर्थञ्जे धृतव्रतः सादरं स्वागतं तेषां बुद्धेश्वर षडङ्गिनाम्। अस्माकं संयोजकाः अद्य न सन्ति, प्रशांत कुमार महला महोदय, परन्तु प्रति अस्तु अस्तु पश्यामः श्वस्यामः। एवं भूताः संयोजकाः महाप्रीत्या कार्यक्रमस्य सञ्चालनं कुर्वन्ति। तदर्थं तेषां वयं स्वागतं कुर्मः। संयोजनां महाप्रीत्या जे कुर्वन्ति क्लमं विना, क्लमं नाम श्रमं कष्टं विना जे महाप्रीत्या संयोजनां कुर्वन्ति सानन्दं स्वागतं तेषां प्रशान्तानां सुमेधसां। तेषां प्रशान्त कुमार महोदयानां वयं स्वागतं कुर्मः। किं एतत् अपि तु समग्र देशस्य विद्वत्पुङ्गवाः महामान्याः विद्वत्तल्लजाः विज्ञाः यशस्विनः प्रथितयशस्काः वरेण्याः विद्वांसः अत्र एकत्रिताः सन्ति। तेषामपि वयं स्वागतं कुर्मः। अस्मिन् प्रसंगे सभास्थले जे सुरवाक्सुधाया मासक्तचित्ता विलसन्ति धीराः। सुरवाक्सुधायां आसक्तचित्ताः जे धीराः अस्मिन् सभास्थले समागताः सन्ति, उपस्थिताः सन्ति, विलसन्ति, विशेषेण लसन्ति। सभास्थले जे सुरवाक्सुधाया मासक्तचित्ता विलसन्ति धीराः। सुस्वागतं स्वागतमत्र तेषां प्रज्ञाधनानां बुधकोविदानां। तेषां प्रज्ञाधनानां वयम् अस्मिन् प्रसंगे स्वागतं सुस्वागतं व्याहरामः। नाहं भवतां काव्यामृत श्रवणे बाधको भविष्यामि। अत्रैव विरमामि। जयतु भारतं, जयतु संस्कृतम्। धन्यवादाः आचार्य प्रमोदचन्द्र मिश्र महोदय। इदानीं दायित्वं प्रशान्त महोदयानाम् उपरि पुनश्च न्यस्तं करोमि। प्रायशः सरस्वती महोदय कुत्रचित् गुरुपूर्णिमायां व्यस्ताः सन्ति, तथैव साक्षात् कार्यक्रमं वयमेव प्रारम्भं कुर्मः। अस्तु। पवित्रायां गुरुपूर्णिमायाम् अत्र उपस्थितेभ्यः सर्वेभ्यः गुरूणां कृते मम प्रणतितिथिः विनिवेदयामि। आदौ अहं क्षमां याचे, यतोहि यथासमयम् अहम् उपस्थित न अस्मि। अस्तु तर्हि अद्य यतोहि अस्माकं सभापतयः न सन्ति, तर्हि वयं साक्षात् विषयप्रवेशं कुर्मः। अद्य जे भवन्ति अस्माकं आधारपुरुषाः ताः महोदयाः इतोपि वारत्रयं मन्ये महोदयाः अस्माकं कार्यक्रमे आगत्य तत्र सन्दर्भ तत्त्वपूर्णं विषयम् अत्र उपस्थापितवत्यः। ताः भवन्ति हिमांशुयोगिनी महोदयाः, हिमांशुयोगिनी व्यासमहोदयाः। अद्य तासाम् आलोच्य विषयः वर्तते गुरु वैशिष्ट्य प्रतिपादिता अष्टकादि काव्येषु गवेषणाधारा। इतः पूर्वं वयं शृण्मः महोदयाः तत्र लब्धवसराः सन्ति। तत्र गुर्जर प्रदेशे गांधीनगरे उमा आर्ट्स एंड नथिबा कॉमर्स महिला महाविद्यालये महोदयाः तत्र अध्यापितवत्यः। संस्कृत विभागस्य विभागीय प्रमुखाः इमाः आसन्। महोदयानां विषये किं वा अहं कथयामि। महोदयानां कृतिः न केवलम् अस्माकं भारतवर्षे, भारतात् बहिरपि तासां कृतिः दरीदृश्यते, प्रचलिताः अस्ति। तासां तत्त्वावधानेन तत्र 12 छात्राः PhD डिग्री उपाधिं लब्धवन्तः। अपि च महोदयानां 150 आर्टिकल् इदानीं यावत् प्रकाशिताः सन्ति। पुनश्च महोदयाः
तत्र बहुभिः पुरस्कारैः सम्मानिताः सन्ति। तत्र साहित्य अकादेमी, गांधीनगर रिसर्च आर्टिकल साहित्य अकादेमी इत्यादि पुरस्कारैः महोदयाः पुरस्कृताः सन्ति। तत्र आन्तर्जातीय स्तरे महोदयानां तत्र प्रबन्धद्वयम् अपि च जातीय स्तरे 18 प्रबन्धाः तासां प्रकाशिताः सन्ति। पुनश्च तत्र न केवलं महोदया अस्मिन् भारतवर्षे तत्र अध्यापनादिकं कुर्वन्ति, अपि तु भारतात् बहिः तत्र अमेरिका, मॉरिशस, बैंकॉक प्रभृतिषु देशेषु तत्र गत्वा तत्र चर्चा संगोष्ठ्यां महोदयाः अंशग्रहणं कृतवत्यः। इति हेतोः महोदयानां कृते व्यासश्री परिवार पक्षतः अहं साधुवादं कृतज्ञतां विनिवेदयामि। तर्हि भवन्तः जानन्ति महोदयाः अस्माकं कृते अपरिचिता न सन्ति, इति हेतोः वयं साक्षात् विषयं प्रति गच्छामः। अद्य तासां विषयः वर्तते गुरु वैशिष्ट्य प्रतिपादित अष्टकादि काव्येषु गवेषणाधारा। यतोहि इतः पूर्वम् अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः यथा उक्तवन्तः, अस्माकं समन्वयकाः बुद्धेश्वर षडङ्गी महोदयाः ते सदैव छात्राणाम् उपकारार्थं यतन्ते। छात्राणां कथम् उपकारः भविष्यति अस्मिन् विषये तेषां चिन्ता वर्तते। इति हेतोः अद्य गुरुपूर्णिमा वर्तते। इति हेतोः गुरु वैशिष्ट्य प्रतिपादित अष्टकादि काव्येषु गवेषणाधारा इति विषयम् आधारीकृत्य अस्माकं समन्वयक महोदयाः आमन्त्रितवन्तः जोगिनी व्यास महोदयाः। इति हेतोः महोदयाः इदानीम् अनुरुध्यन्ते, कृपया भवतीनां विषयं भवत्यः उपस्थापयन्तु इति। धन्यवादाः। द्रवः श्रूयते? श्रूयते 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 श्रूयते। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्रम द्वारा समायोजिते गुरु वैशिष्ट्य प्रतिपादिता अष्टकादि काव्येषु गवेषणाधारा इति विषये अस्याः सरस्वती महोदयाः समागताः सन्ति। तेषां वाक्यद्वयं श्रुत्वा पुनश्च प्रारम्भः। अस्माकं सौभाग्यं गुरुपूर्णिमायां तेषां कार्यबिन्दातः महोदयं सौभाग्यं यत् अस्माकं कार्यक्रमस्य सभापतयः आचार्यः हरिकृष्ण सरस्वती महोदयाः ते यद्यपि कार्यव्यस्ताः सन्ति तथापि अस्माकम् आमन्त्रणं स्वीकृत्य अद्य ते यथासमयम् उपस्थिताः सन्ति। गुरुपूर्णिमावसरे वयम् अस्माकम् आचार्याणां मुखारविन्दात् अस्य कार्यक्रमस्य उद्देश्यम्, अस्य विषयस्य वैशिष्ट्यम् इदानीं वयं शृण्मः, ततः विषयं प्रति अनुसरामः। आचार्य सर्वे अनम्यूट् कृत्वा आदौ तु तेषां कृते प्रणामवाक्यं प्रयच्छन्तु, तदनन्तरं तेषां व्याख्यानं स्यात्। सर्वे अनम्यूट् कुर्वन्तु। अच्छा, धन्यवादाः सर्वेभ्यः। नमो नमः। सर्वे अनम्यूट् कुर्वन्तु। व्यास महोदयाभ्यः नमो नमः। सौराष्ट्रदेशतः समायाताः अस्माकं योगिनी व्यास महोदयाः अद्य तु सर्वासां गुरवः एव भवन्ति। अतः गुरूणां चरणारविन्दयोः प्रणामः प्रथमतः। अस्माकं सर्वेषामपि प्रणामाञ्जलिः भवतां चरणारविन्दे। गुरुपूर्णिमायाः अवसरे भवताम् आशीर्वादेन एव कार्यक्रमः अग्रे सरतु इति विचिन्त्य भारतस्य विद्वत्मण्डली भवतां चरण प्रणतिं प्रयच्छति। नमो नमः। एव नमस्कारः केशवं गच्छति। अस्माकं कृते गुरूणामपि गुरवः भवन्ति तान् व्यासदेवाः। व्यासदेवस्य नाम्ना अद्य गुरुपूर्णिमा परिपाल्यते। व्यासः नाम गुरुः, व्यास एव गुरुः। अस्माभिः यत् गुरुदिवसः परिपाल्यते सेप्टेम्बर् 5 मध्ये, परन्तु अस्माकं परम्परानुसारेण अद्यतनदिवसः एव गुरुदिवसः वा गुरूणां पूजा दिवसः भवति। कुतः व्यासः न केवलम् अस्माकं भारतवर्षस्य
समग्र विश्वस्य एव गुरुः, अतः सः विश्वगुरुः इति कथ्यते। नमोस्तु ते व्यास विशाल बुद्धे फुल्लार बिंदा यतपत्र नेत्र जेन त्वया भारत तैलपूर्णं प्रज्वालितः ज्ञानमयं प्रदीपः। व्यासस्य एतत् वैशिष्ट्यम्। भारत तैलपूर्णः ज्ञानमयः प्रदीपः तेन जः प्रज्वालितः, तेन ज्ञानमयेन प्रदीपेन समग्रं विश्वम् अद्य आलोकितं भवति। भारत अपि अत्र महाभारत नाम्ना अपि प्रसिद्धं। महाभारतं तु एवं एकं ग्रन्थः भवति यस्मिन् ग्रन्थे न केवलं भारतवर्षस्य विश्वस्य अपि सर्वे विषयाः सन्निवेशिताः सन्ति। यत् भारते नास्ति तत् कुत्रापि न विद्यते, यत् कुत्रापि नास्ति तत् भारते अपि न विद्यते। अर्थात समग्रं विश्व ब्रह्मांडं भारते महाभारते एव प्रसिद्धम् अस्ति। भगवान व्यासः एव अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरि अभाललोचन शंभुर्भगवान् बादरायणः, सः स्वयमेव ब्रह्मा विष्णु महेश्वरः। अद्य गुरुदिवसस्य वैशिष्ट्यम् उपलक्ष्य गुरुमाधारीकृत्य जानि जानि काव्यानि विरचितानि तेषु कथं गवेषणाधारा प्रचलति तं विषयम् आधारीकृत्य अस्माकं महामान्याः योगिनी व्यास महोदयाः स्वकीयम् उपस्थापनं करिष्यन्ति। भवन्तः जानन्ति समग्र विश्वे एकमेव तत्त्वं भवति, तदेव गुरुतत्त्वं भवति। गुरु नाम ऋकारः एव भवति अस्माकं गुरुतत्त्वं। ऋकारः चान्धकारश्च, ऋकार एव अन्धकार। गुरुः तेज उच्यते, गुरुः नाम गुः तेज उच्यते, गुः आलोकः, रुः अकारः। अज्ञाननाशनं ब्रह्म गुरुरेव प्रचक्षते। अतः अज्ञान रूपकं यत् अंधकार तत्त्वम् अस्ति तस्य अंधकार तत्त्वस्य एव विनाशनं गुरुतत्त्वेन कर्तुं भवति। अस्माकं कृते सर्वेषां कृते भवन्तः जानन्ति कः शंकराचार्येण उक्तम् अधिगत सकल तत्त्व औ सर्वदा शिष्य प्रिय हिताय जः विद्यते स एव गुरु। अर्थात जानि जानि तत्त्वानि, अष्टादश नाम जानि जानि तत्त्वानि विद्यन्ते। चतुर्णां वेदानां षण्णां वेदांगानां अर्थशास्त्रस्य धर्मशास्त्रस्य आयुर्वेदस्य धनुर्वेदस्य गान्धर्ववेदस्य पुराणानाम् इति एतेषां सर्वेषां तत्त्वानां जः वेत्ता भवति सः गुरुः। पुनः जः सर्वदा शिष्य हिताय एव प्रवर्तते सः अपि गुरुः भवति। शिष्य हितमेव गुरोः प्रथममेव कार्यं। गुरुः भवति हेतवे जगतामेव संसारवसेतवे प्रभवे सर्वविद्यानां संभवे गुरवे नमः। सर्व जगताम् एव हेतवे। यदि जगत् अद्य सृष्टं परिपालितं भवति तर्हि तस्य कारणं भवति गुरुः। यतो वा इमानि भूतानि गुरुतत्त्वं ब्रह्मतत्त्वेन सार्धमेव उपमितम्। संसारार्णवसेतवे। यदि समग्र संसारः एकः अर्णवः भवति तस्य संसारार्णवस्य परितारणार्थम् अपरपार्श्वं गमनार्थं यस्य सेतुः आवश्यकता भवति तादृशः सेतुः भवति स्वयं गुरुः। प्रभवे सर्वविद्यानाम् अष्टादश विद्यानाम् उत्पत्तिस्थलं भवति गुरुतत्त्वम्। संभवे गुरवे नमः। सः संभव स्वरूपः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुगीतायाम् उक्तम् अन्यत्र उक्तं गुरुवष्टके अपि उक्तं न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं शिवशासनतः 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 शिवशासनतः। एतदेव शिवस्य शासनं
गुरोः अधिकं किमपि तत्त्वम् अस्माकं संसारे न विद्यते। नमो नमः श्री गुरुपादुकाभ्यां। ये गुरवः अद्य उपस्थिताः अहं चिन्तयामि अद्य सर्वे गुरवः अस्माकं समग्र संसारः अस्माकं कृते गुरुः। संसारे विद्यमानानि सर्वाणि उपादानानि अस्माकं कृते गुरवः भवन्ति। वयं सर्वे जानीमः यदु अवधूत संवादे 24 गुरूणाम् उल्लेखः भागवते व्यासदेवेन। 24 नाम तत्र अवधूतेन 24 उपादानानि दृष्टानि। अतः तेभ्यः किञ्चित् तेन शिक्षितम्। अतः ते गुरुवाच्याः। वयं जंग वस्तु विशेषं पश्यामः। सः वस्तु विशेषः अस्माकं कृते गुरुसदृशः। कारणं तस्मात् सस्मात् वस्तु विशेषात् वयं किञ्चित् शिक्षितुं समर्थाः भवामः। शरीरे पंचभूतानि सन्ति। क्षिति अप तेज मरुत् व्योम। क्षितितः अपि शिक्षणीयम् अस्ति, जलतः शिक्षणीयम् अस्ति, वायुतः शिक्षणीयम् अस्ति, आकाशतः शिक्षणीयम् अस्ति। आकाशः यथा व्यापकः अस्माकं मानसः हृदयमपि तथा व्यापकं भवतु, विशालः। अच्छा भवतु। लर्निंग इज ए लाइफ लॉन्ग प्रोसेस। गुरुणां यथा महत्त्वं शिष्याणामपि तथैव महत्त्वं विद्यते। अतः सर्वेषामेव एकमेव कार्यं यत् आजीवनं शिक्षा एव शिक्षा उपार्जनीया। एतदर्थम् उक्तं या एका जीवनव्यापिनी प्रक्रिया। आगच्छन्तु वयं सर्वे मिलित्वा प्रोफेसर जोगिनी व्यास महोदयानां भाषणं शृणुमः। तातु अस्माकं कृते मातृसदृशाः गुरुमातृसदृशाः। अतः तासां भाषणम् अस्माकं कृते गुरुपूर्णिमा अवसरे अवश्यम् उत्साहदायकं प्रेरणादायकं भविष्यति, लाभदायकमपि भविष्यति। महान् आनन्दः यत् यस्य गुरोः नाम विश्वगुरोः नाम्ना इयं संस्था अस्माभिः संस्थापिता व्यासदेव नाम्ना। तस्य व्यासदेवस्य जन्म जयन्ती महोत्सवः। तस्मिन्नेव समये अस्माकं व्यासश्री परिवार पक्षतः व्यासस्य कृते अस्माकं प्रणामाञ्जलि प्रदानार्थम् एतादृशः अवसरः रविवासरे एव आगतः। अयमेव महत् भाग्यम् अस्माकं सर्वेषाम्। एतदर्थम् एतत् सर्वमेव भवति भगवतः व्यासस्य कृपा जातम्। व्यासप्रसादात् श्रुतवान्। समग्र गीता एव यद्यपि अर्जुनेन श्रुता भगवतः मुखनिसृता वाणी भवति, किन्तु व्यासस्य यदि अनुग्रहः न स्यात् अर्जुनः एतत् गीतावाक्यं श्रोतुं समर्थः न भविष्यत्। एतदर्थं बारम्बारं सः कथयति व्यासप्रसादात् व्यासेन रचिता। अतः भगवद्गीता व्यासेन एव विरचिता, परमगुरुणा विरचिता। आगच्छन्तु सर्वे व्यासश्री परिवारस्य सदस्याः, गुरुकुल सदस्याः। अत्र अध्यापकाः सन्ति, तरुणाः सन्ति, प्रवीणाः सन्ति, तथापि सर्वे अद्य गुरुकल्पाः। जुक्तिजुक्तचो ग्राह्यं बालादपि सुखादपि। बालादपि किञ्चित् शिक्षणीयमस्ति, सुखादपि सुखमहर्षिः। तस्मादपि शिक्षणीयमस्ति सुखपक्षी। तस्मादपि शिक्षणीयमस्ति सर्वेभ्यः शिक्षणीयमस्ति इति मनसि निधाय व्यासदेवस्य चरणारविन्दयोः प्रणिपातं विनिवेद्य अस्माकं गुरुमातॄणां योगिनी व्यास महोदयानां सर्वे स्वागतं स्वागतं। वयं सर्वे स्वागतं सुस्वागतम् अभिनन्दनं शुभाभिनन्दनं करिष्यामः। अयमेव अस्माकम् अवसरः मंगलमयः भवतु। गुरुणाम् आशीर्वादेन सर्वं विश्वमपि मधुमयं सुधामयं भवतु इति उक्त्वा विरमामि विस्तरात्। धन्यवादाः। नमस्कारः। वयं कृतकृत्याः आचार्याः भवतां वचनं वयं सर्वे मनसि स्थापयामः। शिक्षा भवति जीवनव्यापिनी एका प्रक्रिया। पुनश्च अस्माभिः यस्मात् सकाशात् कापि
प्राप्यते स भाषा अस्माकं गुरु भवितुम् अर्हति। तत्र उच्यते एकमेवाक्षरं जस्तु गुरुशिष्यं प्रबोधयेत् पृथिव्यां नास्ति तद्द्रव्यं यद्दत्त्वा चान्द्रुणी भवेत्। अर्थात् वयं सर्वे भगवन् चरणकमलयोः नतिततिः प्रणतिततिः विनिवेदयाम अस्यां गुरुनायां भवताम् आशीर्वादः अस्माकम् उपरि सर्वेषां तिष्ठतु इति अहं कामयित्वा अग्रे गच्छामः। अस्माकम् आचार्याः भवन्ति अद्य योगिनी व्यास महोदयाः, यासां विषय वर्तते भवन्तः श्रुतवन्तः। तत्र गुरु वैशिष्ट्य प्रतिपादित अष्टकादिकाव्येषु गवेषणाधारा सा इदानीं प्रतिपादिताः महोदयाः इदानीं विषयं प्रतिपादयिष्यन्ति। अतः आचार्याः अनुरुध्यन्ते भवत्यः भवतीनां विषयम् उपस्थापयन्तु इति। गुरु वैशिष्ट्य प्रतिपादिता अष्टकादिकाव्येषु गवेषणाधारा इति विषये अस्याः अभिरूप भूयिष्ठा परिषदः पुरतः अहं मम विचारान् प्रस्तौमि। अयि परममान्याः सभापतयः आचार्याः श्री हरे कृष्ण शतपथी महाभागाः, मान्याः आचार्य मोदचंद्र मिश्र महाशयाः, समन्वयकाः डॉक्टर श्री बुद्धेश्वर षडंगी महोदयाः, मान्याः श्री प्रशांत महाभागाः, मान्याः श्री दुर्गा शंकर शास्त्री महाभागाः, मान्याः सरस्वती समाराधन व्यसनिनः साक्षराः भ्रातरः भगिन्यश्च। अखण्डं पुण्यानां फलमिव च सात्र सुखदं पदं सदनमपि शान्तेः शुभकरम् प्रबुद्धं शास्त्रेषु त्रिगुणरहितं पूर्णगुणिनं हरे कृष्णं वन्दे गुरुमनुपमं शतपथिवरं हरे कृष्णं वन्दे गुरुमनुपमं शतपथिवरम्। यन्नाम श्रवणेन सत्वरमहो भावो वरीवृध्यते। अन्ताराष्ट्रिय कीर्तिभूषितमहो संशोधने शेवधिः। तो वरवर्ति सुपुण्यपुञ्जमहितो चरकर्ति वरं तथा। आचार्य श्री प्रमोद चंद्र विबुधः प्रेम्णात्र वा वन्द्यते। सरस्वती दत्तवर प्रसादो बुद्धेश्वरो शास्त्रशिरोमणिस्तु। विद्वन्मनीषी नित्यं प्रसन्नो बुधील वृंदे शुभकीर्तियुक्तो। कवि कुलचूडामणिः महाकवि कालिदासः यथार्थं निवेदयति अभिज्ञान शाकुन्तलेति सर्वोत्कृष्टे नाटके यत् उत्सवप्रियाः खलु मनुष्याः। आषाढमासस्य शुक्लपक्षस्य पूर्णिमायाः शुभे मंगले धन्ये च अवसरे सर्वे भारतीयाः गुरुपूजनेन विविध स्तोत्रगानेन
आनंदं हर्षं च अनुभवन्ति। गुरोः अद्वितीयता विषयकं पद्यम् एकं प्रस्तौमि। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्याम् नित्यं विमलमचलं सर्वधी साक्षीभूतं भावात्तं त्रिगुणरहितं सद्गुरुं तं नमामि। ये अंतःकरणस्य कामक्रोधादि सर्पाणां विषविनाशाय विषवैद्यस्वरूपे विवेक वैराग्य रूप निधि प्रदायिन्यौ ये बोध प्रदायिन्यौ मोक्ष प्रदायिन्यौ च ताभ्यां पादुकाभ्यां वयं प्रणमामः। अनंत संसार रूपस्य समुद्रस्य तनाय नौका रूपे गुरु भक्ति दायिके आलस्य अज्ञान रूप जड़ता समुद्रस्य शोषणाय वाडवाग्नि रूपे ताभ्यां गुरुपादुकाभ्यां वयं प्रणमामः। विवेकचूडामणि इति ग्रंथः सुप्रसिद्धः अस्ति श्री शंकराचार्यस्य। विवेकचूडामणि ग्रंथे उदारचरितान् सिद्ध सदृशानां पुण्यात्मनां कार्यविषये सत्यम् एव प्रतिपादितं यत् शान्तो महान्तो वसन्ति सन्तो वसन्तवत् लोकहितं चरन्तः तीर्णाः स्वयं भीमभवार्णवं जनान् अहैन्यान् अपि तारयन्तः। अत्यंत शांत प्रकृति वाले महान संत गण वसंत ऋतु की तरह लोक हित में व्यस्त रहते हैं। भयानक संसार सागर को पार करने वाले वे अन्य शरणागत मुमुक्षु जनों को पार करवाते हैं। भगवतः शिवस्य दक्षिणामूर्ति स्वरूपं परमानुग्रहयुक्तम् अस्ति, ज्ञानस्य प्रतीकम् अस्ति। कृष्ण यजुर्वेद संलग्नायां दक्षिणामूर्ति उपनिषदि दक्षिण इति शब्दस्य एक विशिष्टोऽर्थः प्रदर्शितः। तत् शेमुषि दक्षिणा प्रोक्ता सा या भिक्षणे मुखं दक्षिणाभिमुखः प्रोक्तः शिवो सौ ब्रह्मवादिभिः। उपदेशस्य पौनः पुण्येन श्रवणेन मननेन निदिध्यासनेन ज्ञान संपन्न बुद्धेः प्राप्तिर्भवति। एकस्मिन् सुप्रसिद्धे पद्ये निगदितं यत् अज्ञानान्तर्गहनपतितान् आत्मविद्योपदेशैः त्रातुं लोकान् भवदवशिखा ताप पापच्यमानान् मुक्त्वा मौनं वटविटपिनो मूढतो निष्पतन्ति। शम्भो मूर्तिः चरति भुवने शंकराचार्य रूपा। गाढ़ अज्ञान के कारण
आत्मभाव से पतित हुए लोगों को संसार दावाग्नि में रसते देख उनके रक्षा हेतु द्रवित होकर भगवान लोक गुरु श्री शंभु का शास्त्र प्रसिद्ध श्री दक्षिणामूर्ति स्वरूप अपनी स्वभाव सिद्ध मुद्रा एवं वट मूल निवास का त्याग कर नीचे उतरे, भारत में अवतरित हुए और श्री शंकराचार्य के रूप में अध्यात्म विद्या का उपदेश देते हुए विचरण करते हैं। सृष्टि के मूल में जो मौन है वो दक्षिणामूर्ति है, जो प्रपंच उपशम शांत शिव सर्वात्मा अद्वैत है, वही आद्य शंकराचार्य के रूप में अवतरित हुआ। 32 वर्ष की आयु में जन्म से लेकर महाप्रयाण तक उन्होंने जो कुछ किया वह सभी अद्वैत दर्शन की निष्पत्ति है, अद्वैत दर्शन की सिद्धि है, निर्वहन है, मीमांसा है, प्रकटन है। अद्वैताचार्यों की परंपरा है भगवान नारायण, ब्रह्मा, वशिष्ठ, वशिष्ठ पुत्र शक्ति, शक्ति पुत्र पराशर, पराशर पुत्र कृष्ण द्वैपायन व्यास। अभी आदरणीय श्री शतपथी महोदय जी ने बताया, नमोस्तुते व्यास विशाल बुद्धे फुल्ला रविंदा यतपत्र नेत्र येन त्वया भारत तैल पूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः। व्यासपुत्र शुक, शुकदेव जी, शुक शिष्य गौड़पाद, गौड़पाद का शिष्य गोविंदपाद, गोविंदपाद के शिष्य श्री शंकर भगवतपाद तथा श्री शंकराचार्य के 4 प्रमुख शिष्य पद्मपाद, मलक, तोटकाचार्य और सुरेश्वराचार्य। अद्वैताचार्यों की यह परंपरा आज भी वर्तमान में भी प्रवाहित है। आज के इस सौभाग्यपूर्ण पावन अवसर पर हम सभी गुरुवर्य शंकराचार्य के चरणों में प्रणाम करते हैं। विश्वे महान्तमखिलं महनीय रूपं तत्त्वं चिदैकममलं श्रीसारभूतं ज्ञानेन मुक्तिरखिला कथिता च येन तं शङ्करं गुरुवरं प्रणतास्मि नित्यम्। भाष्यं प्रसन्नगभीरं गूढानरूढं संवित्सूपभरितं भवमुक्तिहेतुं बोधाय यस्य कथितं गुणयुक्तं तं शङ्करं गुरुवरं प्रणतोऽस्मि नित्यम्। ज्ञानं हि यस्य सुखदं दुःखनाशकारी ज्ञानं हि यस्य सकलं भवबन्धहारी कार्यं हि यस्य बहुधा जनमोक्षकारी तं शङ्करं गुरुवरं प्रणतास्मि नित्यम्। यन्नामामृतमेव सर्वजनता बुद्धौ परं शङ्करं यद्ध्यानामृतमेव साधनतया चित्ते विधेयं जनैः यत् ज्ञानामृतमेव सर्वविदुषां पाण्डित्यसम्पादकम् तद्धामा
मृतमेव शङ्करमहं वन्दे दयार्द्रं महः। स्तूयते अनेन इति स्तोत्रम् इति स्तोत्र शब्दस्य व्युत्पत्तिः रामायण कालाद् आरभ्य अद्य पर्यन्तं स्तोत्रकारैः तत्त्वविद्भिः वा नैकानि स्तोत्राणि विरचितानि सन्ति। त्रिश्लोकी, चतुश्लोकी, पंचकं, षट्कं, अष्टकं, दशश्लोकी, व्यूषिका, द्वात्रिंशिका, पञ्चाशत् शतश्लोकी, सहस्रश्लोकीश्च रचनाः विहिताः तत्कालिकैः विद्वद्भिः। अलौकिक प्रतिभा संपन्नेन श्री शंकराचार्येण स्वजीवने नैकानि मधुराणि मनोहराणि भावानुभाव ललितात्मक सन्निवेशाणि स्तोत्राणि रचितानि सन्ति। एतानि स्तोत्राणि नित्यनूतनानि भारतवर्ष कीर्तिरूपाणि विबुधान्तरङ्गे चिरकालपर्यन्तम् उट्टङ्कितानि वाणी सरोरुह कासकदीप्तरश्मि सहितानि गीर्वाण वाङ्मये अपूर्वस्थाने शोभितानि सन्ति। विषयो वर्तते महीयान् काल वर्तते अल्पीयान् इति हेतोः स्थितिपुलाकन्यायेन प्रसंगानुरूपं श्री शंकराचार्येण विरचितस्य गुरुष्टकस्य गानम् आस्वादं च कुर्मः। शरीरं सुरूपं भुजङ्गप्रयातः इति छन्दः वर्तते अस्मिन् स्तोत्रे। भवन्तः सर्वे अपि गानं यदि कुर्मः तर्हि अहं धन्य अनुभविष्यामि। शरीरं सुरूपं तथा वा कलत्रं यश्चारुचित्रं धनं मेरुल्यं मनश्चेत् न लग्नं गुरोरङ्घ्रिपद्मे ततः किं षडङ्गादिवेदो यूये शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेत् न लग्नं गुरोरङ्घ्रिपद्मे ततः किं कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवः सर्वमेतद्धिजातं मनश्चेत् न लग्नं गुरोरङ्घ्रिपद्मे ततः किं विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चेत् न लग्नं गुरोरङ्घ्रिपद्मे ततः किं क्षमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दं मनश्चेत् न लग्नं गुरोरङ्घ्रिपद्मे ततः किं यशो मे गतं दीक्षु दान प्रतापात्
जगद्वस्तु सर्वं करेयात् प्रसादात् मनश्चेत् न लग्नं गुरोरङ्घ्रिपद्मे न भोगे न योगे न वा वाजिराजु न कान्तामुखेनैव वित्तेषु चित्तं मनश्चेत् न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मे त्वनर्घ्ये मनश्चेत् न लग्नं गुरोरङ्घ्रिपादे ततः किं ततः किं ततः किं ततः किम्. In the first stanza, it is said that if your focus is not concentrated on the lotus feet of the Guru, then what good is it if your structure or figure of body is gorgeous, your wife is beautiful, you have fame in all four directions, and you have wealth like the size of Mount Meru? What does it all mean? What does it mean? What does it all mean? In the second stanza, what does it matter whether you have fortune, a son, a grandson, wife, home, siblings and sisters and other family members? What does it mean? In the third stanza, you have the 6 sections of the Vedas on your lips. You may recite beautiful poems and you may write excellent or outstanding lines. But what does it all mean? One may believe that they are highly respected in foreign countries, are regarded as blessed in their own country, and are the only person higher than them on the path of virtues. But what it all mean? In the fifth stanza, it is said, when someone is constantly honored and has all the kings, emperors, and emperors of the world admire or adore, bow down to him, what good are these things if his mind is not set on the lotus feet of the Guru? What does it mean? In the sixth stanza, it is said, all of the world's resources are in my hands as a prize for my virtues. Because of that fame that me, kindness, philanthropy and talent have gained, what is the point of everything if even after this the mind is not focused on the feet of Guru's lotus feet? In the seventh stanza, it is said, what use do all these external attractions such as achievement in yoga and meditation, the glamorous face of the wife, and all the wealth and richness of the world serve? What does it imply? What does it signify? In the last and eighth stanza, it is said, the attraction of the mind to stay in the forest or to stay in the house has ended. The desire to achieve any accomplishment has ended. The care has not been taken to keep the body fair and healthy. But if the mind is not at the lotus feet of the Guru, so what is the meaning
of all this, what is the meaning? Whoever reads, studies and recites this collection of 8 verses on Guru remains devoted and attentive to the sayings of the Guru, he, no matter if he is a holy person, ascetic, tapasvi, a king or householder, attains his greatly desired objects, namely the supreme abode of Brahman, the strong and secure of immortality. गुरु शिष्ययोः मीमांसा संदर्भे महामनीष श्री शंकराचार्यस्य कथनं महत्वपूर्णं वरीवर्ति। सर्व वेदांत सिद्धांत सार संग्रहे ग्रंथे तेन निर्देशितम् अविद्या हृदय ग्रंथि बंध मोक्षो यतो भवेत् तम एव गुरुम् इति आहुः गुरु शब्देन योगिनः। व्याकरण शास्त्र दृष्ट्या गुरु इति शब्दस्य उच्चावच प्रकारैः निष्पत्तिः भवति। प्रथमा गृह्णाति ब्रह्म तत्त्वम् उपदिशति असौ इति गुरु। गुरु शब्दे नवमो गणः 9th गण यह ब्रह्म तत्त्वम् उपदिशति सः गुरुः। सेकंड द्वितीया निष्पत्तिः गिरति गिलति शिष्यस्य अविद्याबन्धम् इति असौ गुरुः। गुरु निगरणे 6th गण यह शिष्यस्य अज्ञानबन्धनं निगरति वा छेत्ति सः गुरुः। तृतीयं निर्वचनं गिरति शिष्यस्य दक्षिणकर्णे मंत्रामृतं सिंचति असौ गुरुः। गुरु सेचने प्रथमो शिष्यस्य दक्षिणकर्णपुटे मंत्रात्मकम् अमृतं सिंचति गुरुः कथ्यते। गुरुः गूढरूतो भवति गूढं रौति इति वा गुरुः। यस्य उक्तिः गूढा वा गुह्या अस्ति यः गूढतत्त्वम् उपदिशति सः गुरुः। महर्षि यास्क विरचिते निरुक्त इति ग्रंथे एकस्मिन् मंत्रे गुरुमाहात्म्यं प्रदत्तं य आतृणत्ति अवितथेन कर्णौ अदुःखं कुर्वन् अमृतं संयच्छन् तं मन्येत पितरं मातरं च तस्मै न द्रुह्येत कथमञ्चनाः। सर्वप्रथमं गुरुः सज्ञानाञ्जनशलाकया शिष्यस्य कर्णौ आतृणत्ति अज्ञानं दूरीकरोति। एतादृशं मातृसदृशं पितृसदृशं मन्येत तस्मै कदाचन न द्रुह्येत। अस्माकं प्राचीन तंत्र मंत्र ग्रंथेषु गुरोः विविधाः 12 प्रायः 12 प्रकाराः दर्शिताः। प्रथम है धातुवादी गुरु। जैसे कोई खनिज शास्त्री कुशल खनिज शास्त्री या धातुवादी खान में से विविध धातुओं को विशुद्ध बनाता है, वैसे धातुवादी ठीक उसी तरह धातुवादी गुरु संसार की मलिनता से मलिन शिष्य को तीर्थ यात्रा एवं
विविध व्रतों के माध्यम से विशुद्ध बनाता है। द्वितीय प्रकार है वह है चंदन गुरु। जैसे चंदन वृक्ष के साहचर्य मात्र से उसके साथ संलग्न अन्य वृक्षों में भी सुवास आती है, वैसे जो गुरु अपने साहचर्य में आए हुए साधक भक्ति तथा ज्ञान के सौरभ से सुरभित व सुवासित बनाता है, वह है चंदन गुरु। तृतीय है विचार गुरु। यह गुरु शिष्य साधक की बुद्धि की जड़ता को दूर करके नित्य अनित्य वस्तुओं की विचारणा में प्रेरित करता है, विचार गुरु है। चौथा है अनुग्रह गुरु। यह गुरु कृपा अनुग्रह के माध्यम से शिष्य का अनुशासन भारी परिश्रम के कल्याण के अधिकारी उसको बनाता है। पांचवा है पारस गुरु। जैसे पारस मणि का स्पर्श होते ही धातु सुवर्ण में परिवर्तित होता है, ठीक उसी प्रकार गुरु के हस्त के स्पर्श द्वारा जहाँ दिव्यता का अनुभव होता है वह पारस गुरु है। यहाँ तक के प्रकारों हमने शारीरिक स्पर्श का, गुरु जब शिष्य को स्पर्श करता है उसकी बात कही। अब के जो प्रकार है उसमें गुरु की दृष्टि, दृष्टिपात, श्रवण आदि के आदि मात्र से कल्याण करने वाले गुरुओं का निर्देश है। छठे है कच्छप गुरु। जैसे कूर्म काचबा केवल दृष्टिपात से अपने शिशुओं का, अपने बच्चों का संवर्धन सेवन करता है, ठीक उसी तरह अज्ञान से अनुभवते हुए साधक का केवल अपने दृष्टिपात से अनुग्रह करता है, कल्याण करता है, मुक्तता दिलवाता है, वह कच्छप गुरु है। बाद में है चंद्र गुरु। चंद्र का उदय होते ही दूर सुदूर रहे हुए चंद्रकांत मणि द्रवित होता है, ठीक उसी प्रकार सुदूर के साधक शिष्य जिनके दर्शन से जड़ता से मुक्त होते हैं वे चंद्र है। आठवें है दर्पण गुरु। कोई व्यक्ति दर्पण में, अरिसे में आदर्श अपने मुख और अंगों को किसी भी मुश्किल के बिना देख सकता है। ठीक उसी प्रकार जिनको देखने से ही विश्व के पीछे विद्यमान सत्य तत्व को हम देख सकते हैं, जान सकते हैं, वे दर्पण गुरु है। नौवे है छाया निधि। छाया निधि एक पक्षी का नाम है, जिनकी छाया पड़ते ही व्यक्ति राजा, एक अच्छा नृप बन सकता है, महान राजा बन सकता है। ठीक उसी तरह गुरु की छाया पड़ते ही आत्म राज्य का जो अधिकारी बनता है वह है छाया निधि गुरु। 10वां प्रकार है नाद निधि गुरु। नाद निधि एक अमूल्य पाषाण खंड है, उसका केवल ध्वनि आवाज अपने पास समीप रही हुई धातु को सुवर्ण में परिवर्तित करता है। ठीक उसी प्रकार नाद मात्र से जो गुरु अपने शिष्य का कल्याण करते हैं वो नाद निधि गुरु कहलाते हैं। 11वें हैं क्रौंच पक्षी गुरु। यह पक्षी क्रौंच पक्षी यत् क्रौंच मिथुनाद एकम वाल्मीकि रामायणस्य आदौ
वयं क्रौंच पक्षिणः नाम शृण्मः। क्रौंच पक्षी गुरु, यह पक्षी अपने बच्चों को दरिया के किनारे पर, तट पर रखकर अपने भक्ष्य आहार की अन्वेषण में लंबे समय तक, दीर्घ काल तक चले जाते हैं। वहाँ केवल स्मृति मात्र से अपना संवर्धन करते हैं। ठीक उसी प्रकार स्मरण मात्र से शिष्य के ज्ञान देह को संवर्धित करना क्रौंच पक्षी गुरु कहलाते हैं। और अंत में है सूर्यकांत गुरु। सूर्य के रश्मि, सूर्यकांत नाम के मणि द्वारा जब कोई पर पड़ते हैं तब सूर्य की कोई भी के बिना वो रुई दहन करने लगती है, प्रज्वलित होने लगती है। ठीक उसी प्रकार इस प्रकार के गुरु अपने शिष्य के मनोगत मालिन्य का कर उसको जीवन मुक्त होने का अधिकारी बनाते हैं। शिष्य के भी इतने सारे नाम मैंने यहाँ पर आपको बताने के लिए रखे हैं, लेकिन एक प्रग का उल्लेख करके मैं अपना वक्तव्य समाप्त करना चाहूंगी। शिष्य धर्म का आदर्श है कौत्स और आदर्श दाता रघु। प्रशांत महाभागः, हलो, हाँ, समयः सञ्जातः। तर्हि वदन्तु भवन्तः पञ्चनिमेषाभ्यन्तरे समापयन्तु। ओके। गुरु दक्षिणा देकर मुझे कृतार्थ होने का अवसर दे आप। आज ब्राह्मण कुमार कौत्स का समावर्तन संस्कार संपन्न हुआ। विद्याध्ययन समाप्त हो गया। उसने गुरुदेव से प्रार्थना की, वत्स, इतने समय तक आश्रम में रहकर तुमने जिस श्रद्धा, संयम एवं तत्परता से मेरी सेवा की, मैं उससे परम संतुष्ट हूँ। गुरुदेव ने वात्सल्य स्निग्ध स्वर में कहा, तुम्हारी सेवा ही मेरी दक्षिणा हो गई। शिष्य कहते हैं, किंतु मेरा संतोष तो इससे नहीं होता, आप मुझसे कुछ दक्षिणा मांग लो। कौत्स ने आग्रह किया। यह भारत ही था जहाँ का ऋषि वर्षों तक शिष्य को पुत्र की भांति भरण पोषण तथा शिक्षण करता है और उसकी सेवा से ही संतुष्ट होता है। और यह भी भारत ही था जहाँ कंगाल अकिंचन ब्राह्मण कुमार, जिसके समीप केवल कौपिन के वस्त्र थे और वह भी वलकल के गुरु से मनमानी दक्षिणा मांगने का आग्रह कर रहा था। तुमने मुझसे 14 विद्याएं पढ़ी है। गुरु जी कहा कि तुमने मुझसे 14 विद्याएं पढ़ी है, अतः 14 कोटि सुवर्ण मुद्राएं मुझे दक्षिणा में दो। कौत्स के बार बार आग्रह करने पर गुरु ने झुंझला कर कह दिया, जो आज्ञा भगवन। कौत्स प्रसन्न हो गया। धर्म प्राण भारत में ब्रह्मचारी ब्राह्मण कुमार के लिए कहाँ कुछ अप्राप्य था, किस चिंता करता। वह अयोध्या की ओर प्रस्थान कर दिया, चल पड़ा। अयोध्या की राज्यसभा में कौत्स के पहुंचते ही महाराज रघु ने कौत्स का सत्कार किया, उसके चरण धोए, उसकी पूजा की और हाथ जोड़कर सम्मुख खड़े हो गए। आपके चरण दर्शन करके रघु परिभूत हुआ। आपके पादोदक प्रोक्षण से यह राज सदन पवित्र हुआ। आश्रम निरुपद्रव तो है, किम तपो वर्धते। मेघ समय पर वर्षा करते हैं, निवार ठीक पकते हैं। हिंस्र पशु आश्रम सीमा का व्यतिक्रम तो नहीं करते।
आप सबका तप अभिवर्धित हो रहा है। आप कैसे पधारे, आज्ञा करें। यह सेवक उसका पालन करके अपने को धन्य मानेगा। सम्राट रघु का कुशल प्रश्न केवल प्रश्न नहीं है, यह कौत्स जानता था। उसे पता था कि ऋषि आश्रम में असुविधा उत्पन्न करके धीश, जलाधीश, धान्याधीश आदि को लोकपाल निशंक नहीं रह सकते। देवता स्वयं रघु की कृपा एवं मैत्री के आकांक्षी रहे हैं, परंतु साथ ही कौत्स देख रहे थे कि सम्राट सर्वथा निराभरण है। उनके शरीर पर साधारण वस्त्र मात्र है। साम्राज्ञी के शरीर पर केवल सौभाग्य चिन्ह है और अयोध्या के चक्रवर्ती अतिथि के चरण मिट्टी के पात्र में धोए हैं। स्पष्ट था कि सम्राट ने यज्ञ करके सर्वस्व दान दिया है। इस समय उसके पास कुछ भी नहीं है। आप जैसे प्रतापी प्रजावत्सल धर्मात्मा प्रजापालक जागरूक है, तब हम वनवासियों के आश्रमों की और देखने का भी साहस कोई न कैसे कर सकता है। कौत्स ने कहा, आपका मंगल हो। ऋषि आश्रम सर्वथा निरुपद्रव है। मैं आया तो प्रयोजन से ही था, किंतु सर्वस्व दान करके शुभ्र हुए शारदीय मेघ से तो चातक जैसा कीट भी याचना नहीं करता। रघु आपके प्रयोजन को सुनने का भी अधिकारी नहीं रह गया। सम्राट के स्वर में व्यथा एवं अनुरोध जैसे मूर्तिमान हो गए। गुरुदेव ने मुझसे अध्ययन समाप्ति पर 14 कोटि स्वर्ण मुद्राएं गुरु दक्षिणा में चाहिए है। कौत्स के समय न व्यथा थी न शैथिल्य था। आर्यावर्त में ब्राह्मण के लिए वह अलभ्य नहीं है। आपने मुझे गौरवान्वित किया। यहाँ पधार कर अग्निदेव के समान सुपूजित होकर आप 3 दिन तक यहाँ अग्निशाला में निवास करने की कृपा महाराज ने रघु ने अनुरोध किया। अयोध्या से अतिथि निराश लौट गया, यह अपवाद रघु को नहीं होना चाहिए। कौत्स ने सम्राट का अनुरोध स्वीकार कर लिया। उसी संध्या को महाराज ने अपने मंत्री को आदेश दिया, मेरा रथ शस्त्र सज्ज कर दिया जाए। आज अतिथि अपूर्ण काम अयोध्या में है, अतः राज सदन नहीं जा सकेगा। मैं रथ में शयन करूंगा। यज्ञ में पृथ्वी के समस्त देशों ने दान कर दिया है। मंत्री ने केवल सूचना दी, किसी ने दोबारा अनवसर कर लेने का अन्याय सम्राट नहीं करेंगे। इतना विश्वास मंत्री को था। लोकपाल कुबेर भले देवता है, किंतु अलकापुरी पृथ्वी पर है। मंत्री का समाधान किया, जो पृथ्वी पर रहता है उसे पृथ्वी के पालक को कर देना ही चाहिए। आज तक अयोध्या को कर नहीं दिया है। आवश्यकता नहीं होती तो धनाधीश पर आक्रमण का संकल्प अयोध्या के रक्षक को नहीं करना था। देव कोषागार स्वर्ण मुद्राओं से भरा है। धनाधीश कुबेर पर सम्राट को आक्रमण करना पड़ा। उन अलका के अधीश्वर ने अयोध्या के कोषागार में रात्रि के समय पर ही स्वर्ण की वर्षा की। यह सूचना महाराज रघु प्रातः सूर्योदय के पूर्व उनके कोषाध्यक्ष ने दे दी। भगवान, यह संपूर्ण स्वर्ण राशि आपके निमित्त आई है। महाराज रघु ने कौत्स से प्रार्थना, यह आपकी है, आप इसे स्वीकार करें। आप निमित्त आया धन हमारे किसी प्रयोजन का नहीं है। राजन, आप धर्म पालक हैं।
ब्राह्मण पुत्र स्वर्ण के लोभ में न पड़े, वही आपको अभिष्ट होना चाहिए। ब्राह्मण का तो धन तप ही है। कौत्स ने कहा, गुरु दक्षिणा के लिए 14 कोटि स्वर्ण मुद्रा, उससे एक भी अधिक मैं नहीं ले सकता। स्वर्ण की राशि सम्मुख और उसे स्वीकार करने वाला कोई नहीं। उसे ब्राह्मण कुमार ने ठुकरा दिया और राजा ने पहले ही ठोकर मार रखी थी। धन्य वह भारत धरा, भारत भूमि, धन्य वह काल, जहाँ अब जब इस प्रकार ठुकराया जाता था। कौत्स ने गुरु दक्षिणा देने के लिए मुद्राएं ले ली। शेष मुद्राएं ब्राह्मणों में वितरित कर। आप सभी का इस ज्ञान मंच से मैं हृदय पूर्वक, अंतःकरण पूर्वक आभार मानती हूँ। विशेष परम आदरणीय श्री बुद्धेश्वर षडंगी जी, जो अवसर पर हमें निमंत्रित करते हैं और थोड़ा कुछ पुस्तकों के पास जाने का, अभ्यास करने का इस निमित्त हमें अवसर प्राप्त होता है। शतशः धन्यवादाः। विरमाम्यहम्। बहु शोभनम्। वस्तुतः कालिदासात् आरभ्य शंकराचार्यं यावत् यत् प्रसिद्धचरितं गुरुः वैशिष्ट्यं तदेव भवद्भिः उपस्थापितं। वयं कृतज्ञताः पुनः पुनः एव कर्तव्यं जागरामि। अस्तु महोदयः, सम्यक् रूपेण अत्र गुरु प्रतिपादित गुरोः किं भवति अस्मिन् विषये सम्यक् महोदयाभिः प्रतिपादितं। तत्र आदौ गुरोः स्वरूपं किम् अस्मिन् प्रसङ्गे महोदयाः उक्तवत्यः। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं गुणातीतं गगनसदृशं तमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधि साक्षिभूत भावातीतं त्रिगुणरहितं सद्गुरुं नमामि। अस्मिन् विषये गुरोः स्वरूपं प्रतिपाद्य अनन्तरं महोदयः गुरोः किं भवति, पुनः गुरोः चरणः संलग्नं न भवति तर्हि किं भवति अस्मिन् प्रसङ्गे तत्र गुरुष्टकतः महोदयाभिः तत्र सम्यक् महोदयाभिः सम्यक् प्रतिपादितं। शरीरं स्वरूपं यथा वाकलत्र जशश्चारुचित्रं तुल्यम् अनचन्नलग्नं गुरो अत्र गुरुवाष्टकं प्रतिपाद्य अनन्तरं महोदयः गुरोः माने स्तुति विषये, स्तुतिशब्दस्य का व्युत्पत्ति, स्तूयते अनेन इति स्तुतिः, तत्र शङ्कराचार्य विषये प्रतिपादितवत्यः। तत्र शङ्कराचार्यः गुरोः किं पश्यते अस्मिन् अपि महोदयाभिः सम्यक् प्रतिपादितम्। अस्मिन् महोदयाभिः प्रतिपादितम् इति किं गुरुशब्दस्य निर्वचनं नास्ति तत्तु असो पुनः नाम बन्धम् इति गका सिद्धः पापस्धारकः गुरु निर्वचनं सम्यक् प्रतिपादितं महोदयाभिः।
अनन्तरं गुरूणां तत्र विभक्त विषय तत्र 12 गुरवः भवितुम् अर्हन्ति, यथा धातुवादी गुरु, चंदन गुरु, विचार गुरु, अनुग्रह गुरु, तत्र अनन्तरं कच्छप गुरु, चंद्र गुरु, दर्पण गुरु, छाया गुरु प्रकारेण तत्र गुरु कांत गुरु प्रकारेण तत्र गुरूणां 12 भेदान् महोदयाः प्रतिपादितवत्यः। अनन्तरं कौत्सस्य गुरुदक्षिणा विषये अत्र सम्यक् प्रतिपादितवत्यः। अतः अत्र जे अद्य गुरुपूर्णिमायाम् अस्माकं सर्वे छात्राः तत्र मार्गनिर्देशकाः अत्र संयोजिताः सन्ति। मन्येषां महाकारः भविष्यति तत्र गुरु वैशिष्ट्यम् अहं कथयामि। तत्र गुरु कृपां विना वयं मनागपि चलितुं न शक्नुमः। गुरुः भवति समाजस्य तत्र निर्माता। गुरु यथा इमान् पृच्छति शिष्यान् तथैव गुरोः धयते पृथिव्यां नास्ति तद्द्रव्यं यद्दत् अनुरुणी भवेत्। अतः सर्वे अत्र अस्माकं शोधछात्राः यदि चाणक्यस्य तदेव श्लोकं स्मरिष्यन्ति, यथा खनित्वा हि खनित्रेण भूतले वारिविन्दति तथा गुरुगतां विद्यां शुश्रूषुरधिगच्छति। अर्थात् सेवया एव गुरुगता विद्या प्राप्यते, इत्यत्र नास्ति संदेहस्य लेशः। तर्हि अद्य पवित्रायां अस्माकं गुरूणां च अहं अस्मिन् पवित्रे अवसरे ये अस्माभिः सह संयोजिताः सन्ति ते सर्वे भवन्ति अस्माकं प्रियाः, ते सर्वे भवन्ति अस्माकं शुभाकाङ्क्षिणः। तेषु अस्माकं तत्र रायगंज विश्वविद्यालयस्य संस्कृत विभागस्य अतनु आढ्य महोदयः सन्ति, अतनु बंदोपाध्याय महोदयः सन्ति, अस्माकं तिरुपतितः श्री ललिताराणी महोदयः सन्ति, तत्र गंगाधर मेहर विश्वविद्यालयतः सुनेली देवी महोदयः सन्ति, सुनीता बर्मन महोदयः अपि सन्ति अस्माकं गुरवः, येषाम् अनुकम्पया अस्य अयं कार्यक्रमः प्रचलति। हरेकृष्ण सत्पथी महोदयः आचार्यः अत्र उपस्थिताः सन्ति। तत्र मनोरंजन साहू महोदयः केरलतः उपस्थिताः सन्ति, नारायण नम्बोदरी महोदयः, तत्र अस्माकं आचार्याः प्रातस्मरणीयाः साहित्यशास्त्री सुकृतभूरि परिश्रमः प्रमोदचन्द्र मिश्र महोदयः प्रारम्भतः इदानीं यावत् अस्माभिः सह सन्ति, येषाम् आशीर्वादं वयं सर्वे कामयामहे। तत्र अस्माकं पूर्णचन्द्र उपाध्याय महोदयः सन्ति, पुनश्च अस्य कार्यक्रमस्य निर्देशकः उमाकान्त पण्डा महोदयः, अपि च अस्माकं अस्य कार्यक्रमस्य ये अद्य भवन्ति आधारपुरुषाः जोगिनी व्यास महोदयः अत्र उपस्थिताः सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यः अहं व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां धन्यवादं च अर्पयामि। पुनश्च अत्र आगामिनि भानुवासरे कः कार्यक्रमः भविष्यति, यदि काचित् सूचना वर्तते तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयकान् बुद्धेश्वर षडङ्गी महोदयान् ते कृपया सूचयन्तु। धन्यवादाः अस्माकं प्रशान्त महला महोदयाः संयोजिताः। आगामिनि भानुवासरे जानकी वल्लभ शास्त्री महोदयानां विषय उपरि चर्चा भविष्यति। वक्तारः सन्ति इति अस्तु। पुनश्च योगिनी व्यास महोदयाय एव कृतज्ञतां ज्ञापयामः। इदानीं धन्यवादस्य कालः समागतः। गुरुपूर्णिमायां सर्वेषां गुरूणां अभिनन्दनं पंडा महोदय सम्प्रार्थ्यन्ते सन्ति वा? शान्तिमन्त्रम् उपस्थापयन्तु। यदि पंडा महोदय न सन्ति
ओषधया शान्तिः वनस्पतया शान्तिः विश्वे देवा शान्तिः ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्ति सामा शान्तिरेधि ॐ शान्तिः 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 सर्वेभ्यो नमो नमः। समीप कुर्वन्तु विश्व कल्याणार्थं प्रार्थनां करिष्यामः। सर्वे भवन्तु सुखिनः सर्वे निरामयः सर्वे भद्राणि पश्यन्तु मा कश्चित् भवेत्। ॐ शान्तिः सर्वेभ्यः नमो नमः। ललिता रानी महोदयाय विशेषतया एव धन्यवादं मार्गे नमः नमः।